ईत्वं न ज्ञायते। ईकारः एव नास्ति यदि यण् कस्य। ईकारः यदि नास्ति तर्हि यण् कस्य इति प्रश्नः। परन्तु तदा उत्तरं किं दत्तम्? असिद्धवदत्राभादिति सूत्रस्य प्रवृत्तौ विशेषप्रसङ्गः अपेक्षितः। कः सः? समानाश्रयत्वम् इति। अत्र समानाश्रयत्वं नास्ति। किं निमित्तम्? ईत्वं क्विपं निमित्तीकृत्य ईत्वं। यण् किं निमित्तः? अजादि सुप्रत्ययनिमित्तः। अतः व्याश्रयमेतत्। व्याश्रयत्वात् असिद्धवदत्राभादित्यस्य अत्र अप्रसक्तिः इत्यर्थः। माङ् धातोरेव हि प्रत्ययः। माङ् धातोः क्विप्। धातुत्वम् आगतम्। कुस्य तत्तु बहुश्रेयसी इत्यस्य, वातप्रमी इत्यस्य न। माङ् धातोः क्विपि कृते मी इति रूपं कस्य जातं? बहुश्रेयसी इत्यस्य न, वातप्रमी इत्यस्य। तत्र समाप्तं। तत्र पङ्क्तौ समाप्तिः। ततः अग्रे बहुश्रेयसी शब्दः आरब्धः। तस्य इयसश्च इति। वातप्रमी शब्दे कुत्र अस्ति इयस्? इयसं प्रत्यये एव नास्ति तत्र। एवं पुनरपि पश्यन्तु। श्वः यदि न बुद्धं पुनः श्वः उक्त्वा अग्रे गच्छामः। कुत्र स्थितमासीत् अस्माभिः? पक्षद्वयविचारः आरब्धः आसीत्। एवं वा? नदीसंज्ञायां पक्षद्वयम्। इवर्णस्य नदीसंज्ञा, इवर्णान्तस्य नदीसंज्ञा। उवर्णस्य नदीसंज्ञा दीर्घः विवक्षितः सर्वत्र। यतोहि ह्रस्वे तु घिसंज्ञा अस्ति। तर्हि ईवर्णोवर्णान्तस्य नदीसंज्ञा इति एकः पक्षः प्राप्तः। तक् तक् पक्षे दोषाः प्राप्ताः। आच्छीनद्योर्नुम् इत्यत्र दोषः प्राप्तः। तं मनसि निधाय किं लिखितवान्? इवर्णस्य दीर्घ ईकारस्य नदीसंज्ञा इति पक्षम् आरब्धवान्। तर्हि तत्र दोषः परिहृतः। नदीसंज्ञके परतः कार्यं भवति इति व्याख्या कृता। ततः परं एतेन ह्रस्वनद्यापो नुट् इत्यत्र तर्हि कथं क्रियते? नद्यन्तमिति खलु अपेक्षा इति विचारं कृत्वा वर्णसंज्ञापक्षे कोऽपि क्लेशः एव नास्ति। वर्णः नदी, तदन्तं नद्यन्तं। श्रीशब्दः नद्यन्तः, लक्ष्मीशब्दः नद्यन्तः, सर्वं सम्यक् योजितम्। तर्हि तदन्तसंज्ञापक्षे तर्हि कथं योजनं? लक्ष्मीति नदी, नद्यन्तं नास्ति। श्रीति नदी, नद्यन्तन्न इति विचिन्त्य व्यपदेशिवद्भावादिकमादाय अथवा अवयवे लक्षणां स्वीकृत्य इति विचारः कृतः। तुदन्ती इति रूपसिद्ध्यर्थम् अवयवे लक्षण। एवं खलु? तर्हि अवयवे लक्षण इत्युक्ते निरूढा लक्षण, शक्तिः इत्यत्रैव तात्पर्यं भवति इति नदीसंज्ञाविषये विचारः तत्र समाप्तः। मध्ये तेन पुनः आरब्धं घिसंज्ञाविषये पुनरयं विचारः करणीयः अस्ति इति। घिसंज्ञा किञ्चित् तत्र कश्चन विशेषविषयः अस्ति। यद्यपि अत्र अक्षरैः तद् लिखितं नास्ति, परन्तु अत्र बहवः विषयाः सन्ति। प्रतिषेधपदं किमस्ति? असखि, शेषो घ्यसखि। नदीसंज्ञायां प्रतिषेधपदं नास्ति, घिसंज्ञायां प्रतिषेधपदमस्ति असखि इति। असखि इति प्रतिषेधस्य कुत्र अन्वयः? घिसंज्ञायाम् अन्वयः। विशेष्यभूता विधेयं, विधेयं सर्वदा विशेष्यम्। असखि इति विशेषणं। तर्हि अपरमपि अत्र किमुद्दिश्य घिसंज्ञा विधीयते? इवर्णोवर्णयोर्घिसंज्ञा विधीयते। एवं तर्हि सः पक्षः इदानीं चिन्त्यमानः। इवर्णान्तः इति पक्षस्तु अस्माभिः मूले पठितः। तत्र अवयवसंज्ञापक्षः अपेक्षितः इति अस्माभिः कुत्र दृष्टम्? एकम् उदाहरणम् उक्तमासीत्। अजाद्यदन्तं घ्यन्तात् अजाद्यदन्तं विप्रतिषेधेन इन्द्राग्नि इति रूपसिद्धिः दर्शिता। तर्हि अवयवसंज्ञा अपेक्षिता इति तु अस्ति।
घ्यन्त इदं कौमुद्यां वार्तिकं घ्यन्ताद्यजाद्यदन्तं विप्रतिषेधेन शेखरे एव अस्ति खलु पङ्क्तिः घ्यन्ताद्यजाद्यदन्तं विप्रतिषेधेन इति सङ्गच्छते इति पङ्क्तिरस्ति एवञ्च तर्हि अवयवसंज्ञा अस्ति इति तु सिद्धं तर्हि इवर्णोवर्णयोर्घ्यसंज्ञा भवति इत्यर्थः लब्धः तर्हि असखी इति पदं कथं योजयामः असखी इति पदम् एवं व्याख्यास्यामः इति दीक्षितेन्द्रः प्रथमं व्याख्याति किं लिखितं दीक्षितेन्द्रेण वर्णसंज्ञापक्षे असखि इत्यस्य सखिभिन्नावयवः इत्यर्थः एतावदेव पठ्यते किमस्ति सखिभिन्नस्य अवयवः कः इकारः यतोहि वर्णस्य संज्ञा इति पक्षः तर्हि सखिभिन्नस्य अवयवः यः इकारः तस्य घिसंज्ञा भवति अवयवः यः इकारः सुसखी शब्दः अस्ति अयं सखी शब्दो वा सुसखी शब्दः तर्हि अस्य यः इकारः सखी शब्दस्य इकारः न एवं खलु पंक्तिः तथैव अस्ति वा सखी भिन्नः सुसखी शब्दः सखी भिन्नः सुसखी शब्दः सखी भिन्नस्य अवयवः इकारः सुसखी शब्दे अस्ति अतः सुसखी शब्दस्य घिसंज्ञा भवति इति प्रथम अर्धपङ्क्त्या लभ्यते एवं व्याख्या न करणीया कथं न करणीया अग्रे लिखति सखी शब्दावयवं वर्जयित्वा इति तु न सखी शब्दावयवं वर्जयित्वा पश्यन्तु सुसखी शब्देपि सखी शब्दस्य अवयवः इकारः अस्ति वा अस्त्यैव प्रथमव्याख्यायाः द्वितीयव्याख्यायाः कश्चन भेदः अस्ति प्रथमव्याख्यायां सखी शब्दस्य प्रतिषेधेन सह अन्वयः द्वितीयव्याख्यायाम् इकारस्य प्रतिषेधेन सह अन्वयः पश्यन्तु प्रथमवाक्यं किमासीत् सखी भिन्नः नञः कुत्र अन्वयः सखी शब्देन तर्हि सखी भिन्नस्य अवयवः यः इकारः सुसखी शब्दे सखी भिन्न सुसखी शब्दस्य अवयवः इकारः अस्ति सखी शब्दस्य अवयवः नास्ति खलु सुसखीति सः शब्दः सखी शब्दस्य साक्षात् अवयवः नास्ति इदानीं भेदः केन सह चिन्त्यते इवर्णेन सह न चिन्त्यते भेदः सखिना सह चिन्त्यते तर्हि कथं लिखितं सखी भिन्नस्य सखिना सह भेदः तर्हि सखी भिन्नस्य यः अवयवः इकारः सुसखी इति सखी भिन्नः इत्यस्य अस्ति इति क्व कः अत्र पदार्थः केन पदार्थेन अन्वेति भवतु सः विचारः इदानीं करणीयः नास्ति प्रकृतम् अहम् आदौ गमयितुं प्रयतिष्ये किमस्ति भेदः सखिना सह कृतः सखिना सह भेदस्तु सुसखी शब्दस्य अस्ति तर्हि तत् सुसखी शब्दस्य इकारः अस्ति वा न वा अस्ति तर्हि सखी भिन्नस्य सुसखी शब्दस्य अवयवः इकारः अत्र अस्ति अतः घिसंज्ञा भवति अतः दीक्षितेरुक्तं सुसखी शब्दस्य घिसंज्ञा अस्ति अतः सुसखेः इति रूपम् यदि एवं व्याख्या न क्रियते अन्यथा क्रियते अन्यथा इत्युक्ते तदर्शितं कथम् अन्यथा सखी शब्दस्य अवयवं वर्जयित्वा तर्हि सखी शब्दस्य अवयवः कः इवर्णः तर्हि निषेधः केन सह इवर्णेन सह तर्हि सखी शब्दस्य अवयवः यः इवर्णः तद् भिन्नस्यैव इकारस्य घिसंज्ञा भवति इत्यर्थः तदानीं सुसखी शब्देपि सखी शब्दस्य अवयवः यः इवर्णः तद् भिन्नः अस्ति वा न वर्तते
हाँ, सः सिद्धान्तभूतः पक्षः प्रतिपादनीयः इदानीं। हाँ, कः भेदः तदेव वदन्नस्मि। एकत्र पर्युदासः, पर्युदासः एव खलु अयम् असखी इति। एकत्र पर्युदासः सखिशब्देन सह भवति, अपरत्र पर्युदासः इवर्णेन सह भवति। भेदः केन सह चिन्त्यते? सखिशब्देन इवर्णेन इति भेदः। तर्हि सखिशब्दभेदस्तु सुसखिशब्देऽप्यस्ति, परन्तु सखिशब्दगत इवर्णेन सह भेदस्तु सुसखिशब्दे नास्ति। एवं वा? इत्ययं भेदः जातः। अतः प्रथमव्याख्या समीचीना, द्वितीयव्याख्या दुष्टा, सुसखिशब्दे घिसंज्ञा अपेक्षिता इत्येतावत् स्थितम्। एतस्य कारणं किं? कथम् एवं व्याख्यायते? सखिशब्दस्य इकारः सुसखिशब्देन अस्ति। कथं भेदः केन सह वक्तव्यः? सखिशब्दस्य यः इकारः इति वक्तव्यम्। अतः एव सः दुष्टः पक्षः भवति। सुसखिशब्देऽपि सखिशब्दस्य इकारः इदानीमपि अस्ति, अतः तस्य घिसंज्ञा न भवति इति दोषः प्राप्तः। अत्र सुसखिना इति प्रयोगः कश्चन, अतिसखिना इति प्रयोगः अस्ति। कः प्रयोगः? अतिसखिना। सुसखिना इति वा तथैव भवेत्। अतिसखिना इति प्रयोगे आङो नास्त्रियाम् इति नादेशः कृतः। अयं कदा भवति? सत्यां। तर्हि कथमानेया? प्रथमव्याख्येनैव आनेया। एवं खलु? परन्तु इदं सर्वं हरदत्तस्य अनुरोधेन इति शब्दरत्नकारः वदति। व्याख्यानस्य आवश्यकता नास्ति। विपरीतनियमः न करणीयः इति दीक्षितः वदन्नस्ति। आशयः तत्र एवं न करणीयम् इत्यत्र। पतिः समास एव इत्यत्र एवकारः किमर्थः इति पृष्टे समासे पतिरेव इति नियमः न स्यात्, पतिः समासे एव इति स्यात् इति खलु उच्यते। तद्वदत्र तथा करणीयम् एवं न करणीयम् इत्युक्तम्। परन्तु यत् करणीयम् इत्युक्तं तत् कस्य आशयेन? हरदत्तस्य आशयेन। तर्हि स्वाशयः कः? द्वितीयपक्षे एव स्वाशयः। द्वितीयपक्षः कः? सख्यावयवस्य भेदः विवक्षितः। तर्हि कथं लिखितं? सखिशब्दावयवम् इवर्णं वर्जयित्वा इति सिद्धान्तभूतः पक्षः विवक्षितः। तर्हि सुसखिशब्दस्य भवति वा घिसंज्ञा? न भवति, न भवति। तर्हि यतोहि अत्रापि सखिशब्दस्यैव अवयवः इकारः वर्तते, सखि भिन्नः नास्ति। एवं खलु? भेदस्तु इवर्णेन सह कृतः, न तु सखिशब्देन। तस्मात् तर्हि सुसखिना किम् अतिसखिना इति कथं साध्यते? एवम् इति दोषः प्राप्नोति। सिद्धमस्ति। द्वितीयव्याख्यानं समीचीनमिति शब्दरत्नकारः अभिप्रैति। इदं हरदत्तादि मतानुरोधेन इति कथनेन स्वमतं भिन्नमिति अवगम्यते। तर्हि स्वमतं भिन्नमित्युक्ते द्वितीयं स्यात् तद्। परन्तु द्वितीयमाद्रियते चेत् अतिसखिना इति न भविष्यति। तर्हि कथं तत्? अतिसखिना इति रूपं तु अस्माभिः साधनीयं। तत्र यस्येति च इति सूत्रभाष्ये एषा चिन्ता कृता। तत्र सखिशब्दस्य ख्यत्यात् परस् ख्यत्या न किं सख्यशिश्वी इति भाषायाम् इत्यनेन नीष् प्रत्ययः स्त्रीलिङ्गे सखी इति शब्दः निष्पन्नः। तां सखीम् अतिक्रान्तः, सखायं न सखीम् अतिक्रान्तः इत्यर्थे कः शब्दः? अतिसखी इति जातं, तस्य पुनः ह्रस्वः भवति,
गोस्त्रियोरुपसर्जनस्य अतिसखि इति शब्दः निष्पन्नः। कः शब्दः? अतिसखि। अस्य अतिसखि शब्दस्य किं रूपम्? अतिसखिना ब्राह्मणेन इति रूपम्। तर्हि कः भेदः जातः? का रूपसिद्धिः इति द्रष्टव्यम्। सखिशब्दात् निष्कृतः, अग्रे का रूपसिद्धिः? सखि ई इत्यस्य किं करणीयं? यस्येति च इति करणीयम्। भाष्यकारः एतत् चिन्तयति यस्येति च इति सूत्रे इति ग्रहणं मास्तु। किं ग्रहणं मास्तु? ईकारग्रहणं मास्तु। तर्हि अत्र किं करणीयं मया? सवर्णदीर्घः करणीयः। सवर्णदीर्घः कृतश्चेत् सखी इत्यत्र योऽयमिदानीं दीर्घ ईकारः सः पूर्वान्तवद्भावेन सखेः अवयवः। एवं वा? पूर्वं ह्रस्वः आसीत्, सवर्णदीर्घ एकादेशे सः यः ईकारः सः पूर्वान्तवद्भावेन सख्यवयवः। एवं तदानीं द्वितीयव्याख्या आश्रियते चेत् किं न भवितुं शक्नोति? अतिसखिना इति भवितुं न शक्नोति। यतोहि का अस्माकं व्याख्या? द्वितीयव्याख्या सखिशब्द किमस्ति? सखिशब्दावयवं वर्जयित्वा पूर्वान्तवद्भावेन अयम् ईकारः सखिशब्दस्य अवयवः, तं वर्जयित्वा तर्हि अतिसखिना भवति वा? न भवति। अतः एव यस्येति च इति सूत्रे ईकारः अपेक्षितः। सवर्णदीर्घं कुर्मश्चेत् अतिसखिना इति रूपं न भवति। तर्हि लोपं कुर्मश्चेत् भवति वा? भवति। कथं भवति? सखी इति अस्ति, सखि इत्यस्ति। यस्येति च इत्यनेन ह्रस्व इकारस्य लोपः। तर्हि अवशिष्टः यः दीर्घ ईकारः सः सख्यवयवो वा? न, स तु प्रत्ययः। इदानीं पूर्वान्तवद्भावोऽपि नास्ति, परादिवद् किमपि एकादेशः एव नास्ति अत्र। तर्हि अयं सख्यवयवो वा? नास्ति अयं सख्यवयवः। तर्हि अतिसखि इति ह्रस्वान्तः यः निष्पद्यते तत्र यः इकारः सः ङीषः वर्तते। सखेरवयवो वा? नास्ति। तर्हि घिसंज्ञा भवति। रूपं किम्? अतिसखिना। समीचीनं। तर्हि यस्येति च इति सूत्रे ईकारे परतः लोपस्य किं प्रयोजनं दर्शयति भाष्यकारः? अतिसखिना इत्यत्र घिसंज्ञा प्रयोजनम् इति दर्शयति। एतावत् अवगतं वा? घिसंज्ञा कस्य प्रयोजनं? ईकारे परतः लोपविधानस्य प्रयोजनं। सम्यक्। भवदुक्तप्रकारेण नाम अत्र व्याख्याद्वयमासीत्। प्रथमपक्षं स्वीकुर्मश्चेत् यस्येति चेति लोपो वा भवतु, सवर्णदीर्घो वा भवतु, सखिशब्दः अतिसखिशब्दो वा न, तर्हि पूर्वमेव घिसंज्ञा सिद्धा अस्ति। तर्हि लोपे कृते दीर्घे कृते च अतिसखिना इति रूपं भवत्येव। एवं खलु? तर्हि लोपस्य इदं फलं कथम्? तत्फलं भवति यदन्यथा न भवति। एवं खलु? तदेव तस्य प्रयोजनं यदन्येन न सिद्ध्यति। तर्हि ईकारे परतः लोपविधानस्य प्रयोजनं वदति अतिसखिना इत्यत्र घिसंज्ञा सिद्धिः। तत् फलं कदा सिद्ध्यति? द्वितीयपक्षः यदि आश्रियते तर्ह्येव सिद्ध्यति इति शब्दरत्नकारस्य आशयः। अतः सः किं वदति? इदं हरदत्तानुरोधेन इति वदति। एतावदवगतं? गृहीतं वा? पङ्क्तिः तथैव इदं हरदत्तानुरोधेन इति अस्याः पङ्क्तेः एतावान् आशयः। ततः अग्रे बहुश्रेयसी शब्दे संबोधने किं रूपं साध्यं?
व्याख्यानं स्वीकृत्य यदि पूर्वसवर्णदीर्घं कुर्मः तथा सत्त्वे पूर्वान्तवद्भावेन पुनः यदि इकारम् आश्रित्य संज्ञा भवितुमर्हति अर्हति। तदानीं यस्येति च इति लोपे ईकारग्रहणस्य प्रयोजनं न सिद्ध्यति खलु। किं प्रयोजनं? भाष्यकारस्तु वदति ईकारग्रहणस्य अतिसखिना इत्यत्र घिसंज्ञासिद्धिः पदम्। घिसंज्ञासिद्धिः इति न वदति, अतिसखिना इति रूपसिद्धिः। तत्तु कदा भवति? घिसंज्ञा अस्ति चेत् खलु आङ्गोनास्त्रियाम्। एवम् अस्तु। इदानीं बहुश्रेयसी शब्दस्य सम्बोधने किं रूपम्? हे बहुश्रेयसी अम्बार्थनद्योर्ह्रस्वः। तर्हि आदौ नदीसंज्ञा साध्या। कुत्र? बहुश्रेयसी इति शब्दे। कथं निष्पादितः बहुश्रेयसी शब्दः? श्रेयस्यः यस्य सः इति निष्पादितः। अत्र स्त्रीप्रत्ययान्तः कः? श्रेयसी शब्दः। बहुश्रेयसी शब्दस्तु स्त्रीप्रत्ययान्तो नास्ति। एवं खलु? स्त्रीप्रत्ययान्तः नास्ति इत्यस्य कः अर्थः? अयं स्त्रियं न वक्ति। बहुश्रेयसी शब्दः किं वदति? पुमांसं खलु वक्ति। तर्हि स्त्रीत्वोपसर्जन पुंवाचकः अयं बहुश्रेयसी शब्दः। कथम्? उपसर्जनं नाम गौणं। तर्हि अत्र स्त्रीत्वं गौणं, पुंस्त्वं प्रधानम्। अतः अयं कीदृशः शब्दः? स्त्रीत्वोपसर्जनः पुंस्त्वस्य वाचकः। यदि पुंसि वर्तते पुंवाचकः तर्हि यूस्त्र्याख्यौ नदी इति कथम् इति शङ्का जागृता। तदा तत्र उत्तरं लिखितं प्रथमलिङ्गग्रहणञ्च इति। एतद् वार्तिकम्। इदं वार्तिकम् अपेक्षितं न वा इति इदानीं विचार्यते। प्रथमलिङ्गग्रहणञ्च कः अर्थः अस्य वार्तिकस्य? कः वक्ति? कः अर्थः? समासात् प्राक् वृत्तिप्रवृत्तेः प्राक् इति वक्तुं स्वीकुर्मः। समासः अपि एका वृत्तिः, अतः सामान्येन व्यपदेशः वृत्तिः। तर्हि समासादिवृत्तिप्रवृत्तेः पूर्वम् इदानीं स्त्र्याख्यस्य उपसर्जनत्वेपि नदीत्वं वक्तव्यम् इति खलु। पूर्वं स्त्रीत्वविशिष्टस्य वाचकस्य इदानीम् उपसर्जनत्वेपि, उपसर्जनत्वं नाम गुणभूतस्त्रीत्ववाचकत्वम् अस्ति चेदपि किं वक्तव्यं? नदीसंज्ञा वक्तव्या। सामान्येन अन्वयः प्रकृतेऽपि बहुश्रेयसी इत्यत्र श्रेयसी इति शब्दः समासात् पूर्वं स्त्रीत्वस्य वाचकः। इदानीं पुमांसं वक्ति चेदपि तस्य किं वक्तव्यं? नदीसंज्ञा वक्तव्या। अम्बार्थनद्योर्ह्रस्य हे बहुश्रेयसी। अत्र इदानीं विचारः क्रियते। एतत् वाक्यं किमर्थम् अपेक्षितम्? यथोद्देशं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषम् इति पक्षद्वयम्। यथोद्देशपक्षे कार्यमनपेक्ष्य एव संज्ञाः प्रवर्तन्ते। एवम् एतत् बहुधा श्रुतं स्यात् मनोरमा-पाठे एव। अर्थवत्सूत्रादारभ्यैव कार्यकालपक्षः यथोद्देशपक्षः, कार्यकालपक्षः यथोद्देशपक्षः। ननु काण्डे इत्यादौ यथोद्देशपक्षमाश्रित्य कार्यकाल अस्त्यैव सर्वं। तर्हि प्रकृतेपि सैव विचारः। तर्हि कार्यकालं यथोद्देशम् इति पक्षद्वयम्। यथोद्देशपक्षे तु इदं वाक्यं नापेक्षितं। कथं नापेक्षितं? श्रेयसी शब्दः पूर्वं नदी संज्ञां प्राप्तुम् अर्हति, स्त्रियं वक्ति। तर्हि पूर्वमेव या प्राप्ता तत्र नदी संज्ञा, तदा कार्यमस्ति वा न वा न चिन्तयामः वयं। तत्र ज्ञानमात्रेण सन्तुष्यत् यथाश्रुतग्राही प्रतिपत्रपेक्षोऽयं पक्षः इति परिभाषेन्दुशेखरे अस्ति। अर्थात् एतदेवं भवति। किमर्थमिति प्रश्नो नास्ति। एतत्
एवं भवति तावदेव गुरुणा उक्तं श्रुतं कारणं न पृष्टम् इतिवद् यः पक्षः सः यथोद्देशपक्षः कार्यम् अदृष्ट्वा योग्यता अस्ति चेत् संज्ञाः क्रियन्ते। तर्हि अत्र श्रेयसी शब्दस्य स्त्रीत्ववाचकत्वरूपयोग्यता दृष्टा, अतः किं क्रियते? नदी संज्ञा क्रियते। सा समासानन्तरमपि अनुवर्तते। एकवारं कृता संज्ञा अनन्तरं तस्य उपसर्जनत्वम् आगतम्, इदानीं पूर्वं कृतं निवर्तते वा? यथा भुक्तवन्तं प्रति मा भुक्ताः इत्युच्यते। कश्चन भोजनार्थम् उपविष्टः स्वस्मै परिवेशितं सर्वं भुक्तवान्, तदानीं परिवेशकस्य ज्ञानं जातम्, एतदत्र नासीत् अन्यत्र परिवेशनीयम् आसीत् इति। सः कलहं करोति, एतद् भवतः न इति। किं प्रत्यागच्छति वा? प्रत्यागच्छेत्, पुनः भोक्तुं शक्यते वा? पुनस्तु भोक्तुं न शक्यते। अतः भुक्तवन्तं प्रति मा भुक्ताः इति न्यायेनानुरोधेन कृतस्य कार्यस्य अन्तरङ्गत्वात् प्रवृत्तस्य निवृत्तिः न क्रियते। कस्मिन् पक्षे? यथोद्देशपक्षे। तस्मिन् पक्षे इदं वाक्यम् अनुवादवाक्यम्। प्रथमलिङ्गग्रहणञ्च इति वाक्यम् अनुवादवाक्यम्। अनुवादः नाम स्थितस्य विवरणभूतं वाक्यम्। स्थितस्य गतिश्चिन्तनीया इत्युच्यते खलु। एतदेवं स्थितम् इति विवृणोति, तावदेव तेन क्रियते। तर्हि कार्यकालपक्षे तु इदं वाक्यं विध्यर्थम् अपेक्षितम् इति मूलम्। कार्यकालपक्षे कार्येण काल्यते स्वसन्निधिं प्राप्यते इति कार्यकालम्। अर्थात् क्रियायां कर्तव्यायां संज्ञासूत्राणि उपस्थितानि भवन्ति। ह्रस्वः कर्तव्योऽस्ति, तस्याम् अवस्थायां यूस्त्र्याख्यो नदी इति नदीसंज्ञया उपस्थितेन भवितव्यम्। तर्हि अत्र इदानीं यदा नदीसंज्ञा कर्तव्या अस्ति तस्याम् अवस्थायाम् अत्र स्त्र्याख्यत्वं नास्ति। अतः प्रथमलिङ्गग्रहणञ्च इति वार्तिकमादाय एव किं कार्यमस्माभिः? नदीसंज्ञा कार्या इति। कस्मिन् पक्षे? कार्यकालपक्षे इति। केषामाशयः? अत्र मूलकारस्य आशयः। पङ्क्तिः तथैव अस्ति। वृत्तेः प्रागित्यर्थः। पूर्वमित्यस्य अर्थः प्रसिद्धः। वृत्तेः प्रागित्यर्थः वक्तव्यमिति। संज्ञायाः यतोद्देशप्रवृत्तौ न्यायसिद्धमिदं, कार्यकालत्वे तु वाचनिकम्। अवगतं खलु? इतः ऊर्ध्वम् उपरि चिन्ता क्रियते। शब्दरत्नकारः एतद् अङ्गीकारं न प्रकटयति। अत्र तस्य विरोधोऽस्ति। कार्यकालपक्षे वृत्तेः प्राग् वर्तमानं स्त्रीत्वम् आदाय करणीयम् इति विशेषरूपेण विधिः अपेक्षिता। स्वतः तत्र नदीसंज्ञा प्राप्तिं नार्हति। यतोहि कार्यं कस्य अस्ति? बहुश्रेयसी इत्यस्य अस्ति, श्रेयसी इत्यस्य नास्ति। तर्हि यस्य कार्यचिकीर्षा तत्र तद्धर्मसत्त्वे संज्ञा भवति। कुत्र कार्यचिकीर्षा? बहुश्रेयसी। तत्र कः धर्मः अपेक्षितः? स्त्रीत्वं। सः नास्ति। अतः तदानीं एतेन वाक्येन एव कार्यं साधनीयं भवति। अतः तदानीं विधिः अपेक्षितः, नूतनः विधिः अपेक्षितः इति। श्रेयसी इत्यस्य स्त्रीत्वमस्ति, बहुश्रेयसी इत्यस्य तु नास्ति। कस्मिन् पक्षे? उभयसंज्ञापक्षेऽपि श्रेयसी इत्यस्यैव नदीसंज्ञा। विहितविशेषणत्वं कुत्रापि नाश्रितं। परविशेषणत्वमेव सर्वत्र अस्ति। दोषः एव न उपलभ्यते। नद्यन्तस्य ह्रस्वः। नदीसंज्ञा कस्य? बहुश्रेयसी इत्यस्य वा श्रेयसी इत्यत्र ईकारस्य वा कस्य वा भवतु, नद्यन्तत्वं तु आनेतुं शक्यते बहुश्रेयसी इत्यत्र। तद्वयं विचिन्तयामः इत्येव दीक्षितानाम् आशयः। कार्यकालपक्षे
वृत्तेः प्राग् वर्तमानः धर्मः वृत्त्यनन्तरं नष्टः भवति इति विचिन्त्य एव कार्यकालपक्षे एतद् विशेषेण साध्यम् इति वदति दीक्षितेन्द्रः। अतिदेशानाम् अपेक्षा कदा भवति? धर्माभावे। सः धर्मः नास्ति चेत् खलु अतिदेशस्य अपेक्षा। एतद् अतिदेशवत् प्रथमलिङ्गग्रहणञ्च इति अतिदेशः खलु। पूर्वं वर्तमानमप्यादाय इदानीं करणीयमिति अतिदिशति। अतः अयं कस्मिन् पक्षे? भवदुक्तपक्षे एव। एकार्थी भावः इति काचित् वृत्तिरस्ति इति मत्वैव इदं सर्वं चिन्त्यते। नास्ति इत्येव इतः परं वक्तव्यम्। यथोद्देशपक्षे प्रवृत्ता संज्ञा निवृत्ता न भवति। बाधो नास्ति खलु, निवृत्ता न भवति। संज्ञान्तनत्येति स्वोपसर्जन अन्य स्वार्थत्यागः इत्यस्य सर्वात्मना स्वार्थस्य अनुपस्थापकत्वं न, स्वोपसर्जन विशिष्टार्थोपस्थापकत्वम् इति। स्वार्थोऽपि अस्ति, सः विशेष्यो न इत्याशयः। जहत्स्वार्थायामपि यदि सर्वं त्यज्यते तर्हि वृत्त्या वा सः अर्थः कथं बोधयितुं शक्यः? अनुपस्थितश्चेदर्थः कथं बोधयितुं शक्यः? अस्ति कश्चित् अर्थः, तत्र पांसूदकवदेतद्भवति इति कैयटस्य पङ्क्तिः। पांसूदकं मृत् मिश्रित उदकं, ततः परं मृत् कुत्र अस्ति उदकं कुत्र अस्ति इति न बुध्यते। अतः स्वार्थो नास्ति इत्युच्यते। पृथक्तया उपस्थापनं भवितुं नार्हति इति कृत्वा त्यागः इति उपदेशः। केवलनदी संज्ञा श्रेयसी शब्दस्य कुत्र? बहुश्रेयस्यां। श्रेयसं तस्य बहु कर्तुं शक्यः। स्त्रीप्रत्ययविशिष्टस्य श्रेयसी इत्यस्यैव खलु अन्ततः इष्यते। पूर्वं स्त्र्याख्यस्य उपसर्जनत्वेपि इदानीं कस्य विधीयते? नास्ति, पूर्वमेव प्रवृत्ता, श्रेयसी इत्यस्यैव प्रवृत्ता। अग्रेपि कस्य इष्टा? बहुश्रेयसी इत्यस्य इष्टा। अत्र पङ्क्तिः संज्ञायाः यथोद्देशे प्रवृत्तं न्यायसिद्धं कार्यकालत्वे तु वाचनिकम्। वाचनिकं वाचनिकं नाम वचनरूपेण पठनीयं, पठितम् इत्याशयः। अन्तरङ्गत्वात् पूर्वं प्रवृत्तनद्यन्ततया एव इदं यथोद्देशपक्षमादाय वदति। कथं न्यायसिद्धत्वम् इति प्रतिपादयति। अन्तरङ्गत्वात्, अन्तरङ्गत्वं कथं? समासवृत्त्यनपेक्ष्य पूर्वमेव प्रवृत्ता सा संज्ञा, अतः अन्तरङ्गत्वं यथोद्देशपक्षे। पूर्वं प्रवृत्तनद्यन्ततया एव समुदाये तत्संज्ञत्वात् कार्यसिद्धिरिति भावः। ततः अग्रे वाचनिकमिति। तत्र विप्रतिपत्तिः। स्त्रीत्वविशिष्टार्थमात्रबोधकस्यैव संज्ञा इत्यभिमानेन इदम्। तर्हि अभिमानेन इति पदमागतमित्युक्ते स्वारस्यं नास्ति इत्यर्थः गमतः। श्रेयसी शब्दस्य नदीत्वं तथैव अवशिष्टं। यस्य प्रवृत्तं तस्यैव खलु अनुवर्तते। कार्यकालपक्षे चिन्त्यते दीक्षितेन्द्रस्य कः अभिमानः इति वदति। स्त्रीत्वविशिष्टार्थमात्रबोधकस्यैव संज्ञा, अर्थात् यः शब्दः स्त्रीत्वमेव बोधयितुं समर्थः, स्त्रीत्वोपसर्जन अन्यार्थं नैव बोधयति, तस्यैव नदी संज्ञा भवति इति विचिन्त्य एवम् उच्यते। कः आशयः? बहुश्रेयसी शब्दे स्त्रीत्वमात्रं न बुध्यते, तद्विना अन्यदपि किञ्चित् बुध्यते, तेन सह किञ्चित् अन्यदपि बुध्यते इति कृत्वा केवलस्त्रीबोधकत्वाभावेन अत्र नदी संज्ञा भवितुं नार्हति इति दीक्षितेन्द्रश्चिन्तयति। एतस्य कः आशयः? स्वार्थं बोधयति,
स्वेन सह अन्यदपि अर्थं बोधयति चेत् स्वार्थस्तु बोधितः। एवं स्वार्थस्तु तत्र उपस्थितः, उपसर्जनत्वेन वा प्राधान्येन वा स्वार्थस्तु उपस्थितः इति कृत्वा नदीसंज्ञा भवति इति तस्य आशयः। तत् पूर्ण यदा पठनं भवति तदा इतोपि स्फुटतया अवगम्यते। ततः अग्रे जहत्स्वार्था वृत्तित्वाभिमानेन वा इति एतेन यत् पृष्टम्, एकार्थी भावं मत्वा वा इति। नागेशस्य अथवा शब्दरत्नकृतः अयमाशयः। जहत्स्वार्था तु तत्रैव यत्र रूढिर्विरोधिनी, रूढ्यर्थस्य बाधः भवति चेदेव जहत्स्वार्था वृत्तिः, अन्यत्र सर्वत्र अजहत्स्वार्था वृत्तिः इति तस्य मतम्। सः एकार्थी भावः इति विशिष्टसामर्थ्यं न अपेक्षितम् इति वदति। यत्र इदानीं पङ्कजशब्दे तत्र तु अपेक्षितम्। यत्र रूढिविरोधः भवति, योगार्थेन रूढिविरोधः भवति, तत्र त्यागः, अन्यत्र तु नास्ति इति तस्य आशयः। अतः किं वदति सः, जहत्स्वार्था वृत्तिः इति पक्षमादृत्य वा एवमुच्यते, अर्थात् मत्पक्षः सः न। तर्हि मत्पक्षः कः, कुतः? पक्षः उपस्थाप्यते चेत् नालं, कारणमपि दर्शनीयम्। अतः तत् कारणम् इदानीं भाष्यसम्मतिं दर्शयति। मम पक्षे भाष्यानुग्रहः अस्ति। कः सः अनुग्रहः? भाष्यकृता विशिष्टमात्रस्य बोधकः यदा शब्दः भवति तदा एव तस्य नदीसंज्ञा भवति इति दीक्षितानां मतम्। तदभिमानं तत् सम्यक् नास्ति इति शब्दरत्नकारे उक्तम्। एवं जहत्स्वार्थवृत्तित्वाभिमानेन जहत्स्वार्थवृत्तित्वाभिमानेन इत्युक्ते अवयवार्थः सर्वात्मना नष्टः, सः पृथक्तया नैव उपस्थितः। जहत्स्वार्थवृत्त्यां स्वार्थः नैव उपस्थितः विशेष्यतया इति कृत्वा, विशेषतया वा विशेषणतया पार्थक्येन न उपस्थितः इति कृत्वा स्त्रीत्वस्य बोधो नास्ति। स्त्रीत्वोपसर्जनस्य पुंस्त्वस्यैव बोधः, स्त्रीत्वस्य पार्थक्येन बोधः एव नास्ति। यतोहि बहुश्रेयसी शब्दः पुंसि वर्तते इति विचिन्त्य एतदेव उच्यते इत्युक्तम्। तर्हि स्वपक्षम् इतः परं भाष्यसम्मतिं प्रदर्श्य दर्शयति। भाष्यकृता तु अजहत्स्वार्थायाम् अवयवस्य नित्यस्त्रीत्वविशिष्टार्थबोधकत्वेन किं भाष्यकृता तु अजहत्स्वार्थायाम् अवयवस्य नित्यस्त्रीत्वविशिष्टार्थबोधजनकत्वेन तस्य संज्ञायां, का संज्ञा? नदीसंज्ञा। तर्हि किं वक्तुमिच्छति? अजहत्स्वार्था यदा वृत्तिर्भवति तदानीं यद्यपि स्वोपसर्जनत्वेन अन्यः अर्थः उपस्थाप्यते, अथापि स्वार्थः उपस्थाप्यते इत्येतन्मात्रं दृष्ट्वा अवयवस्य, तत्र पूर्णस्य इति न उच्यमानम्, अजहत्स्वार्थायां वृत्तौ अवयवस्य, कस्य? श्रेयसीति शब्दस्य स्त्रीत्वर्थबोधकत्वमस्ति। तावन्मात्रमादाय किं कर्तुं शक्यते? नदीसंज्ञा कर्तुं शक्या इति उक्त्वा एतद् वाक्यमेव प्रत्याख्यातम्। किं वाक्यं प्रत्याख्यातं? प्रथमलिङ्गग्रहणञ्च इति वाक्यं प्रत्याख्यातम्। अत्रापि मतभेदः अस्ति। कैयटः प्रत्याख्यानं केवलं यथोद्देशपक्षमादायैव समर्थयति, अत्र तु कार्यकालपक्षेपि समर्थनं भवति इति अयमिदानीं दर्शयति। तर्हि जहत्स्वार्था, तत्र किमस्ति? भाष्यकृता अजहत्स्वार्थायाम् अवयवस्य श्रेयसी इत्यस्य नित्यस्त्रीत्वविशिष्टार्थबोधकत्वेन एवं तस्य संज्ञायां, तस्य इत्युक्ते अवयवस्य संज्ञायाम् इति एकं गतं। तावत् समाप्तं। बहुश्रेयसी शब्दविषये अस्माभिरुक्तं। सम्यक्। प्रथमलिङ्गग्रहणञ्च इत्येतत् अन्यत्रापि अपेक्षितं। यथा कुमारीव आचरति,
कुमारीमिच्छन् इत्यर्थे कुमारी शब्दात् पिपं कृत्वा वयम् ईकारान्त कुमारी शब्दम् आनयामः। अग्रे अत्रैव अस्ति। अथवा करकुटी, करकुटी इत्युक्ते तृणमयः पुमान्। क्षेत्रे पक्षिणां दूरनिवासार्थम् एवं बध्यते खलु। तृणमयः कश्चन पुरुषः, पुरुषसदृशः, पुरुषो न मूर्तिविशेषः, सः करकुटी तृणमयः पुमान्। तर्हि तद्वत् आचरति कश्चन, तदिच्छति कश्चन ब्राह्मणः इत्यर्थे करकुटी शब्दात् पिप्। अत्र समासः अस्ति वा? अत्र समासः अस्ति वा? अत्र तु समासो नास्ति। तर्हि परन्तु अत्र नदीसंज्ञा तु अस्माकम् अपेक्षिता। कुमारी शब्दे नदीसंज्ञा तु अपेक्षिता। कथमानीयते? तदेव वाक्यम् अवयवस्त्रीविषयत्वात्। यद्यपि अत्र कुमारी शब्दात् यदा पुरतः प्रत्ययः कृतः तदा कः अर्थः लब्धः? कुमारी इव आचरति, कुमारी इव आचरति। तर्हि वृत्तिप्रवृत्तेः प्राग्, अतः पूर्वं पूर्वम् इत्यस्य वृत्तेः प्राग् इत्यर्थः। समासात् प्राग् इति नोक्तम्। वृत्तेः प्राग्, वृत्तिः क्यजन्तत्वमपि वृत्तिः, क्विबन्तत्वमपि वृत्तिरेव, कृद्वृत्तिः सा। तर्हि कुमारी इति सदृशे ईकारान्ते अवयवे क्यजन्तेन, क्यज् रहिते, क्यज् तु अनन्तरं गच्छति, क्यज् रहिते कुमारी इत्यस्मिन् किमस्ति? स्त्रीत्वविशिष्टार्थबोधकत्वमस्ति। एवं तन्मात्रमादाय किं भवितुमर्हति? नदीसंज्ञा भवितुमर्हति। अतः कुमारी करकुटी शब्दयोरपि नदीसंज्ञा सिद्धा भवति इति योजितम्। ततः पश्यन्तु, कुमार्यै ब्राह्मणाय, करकुट्यै ब्राह्मणाय इत्यादौ क्विलुब्विषये आनुपूर्व्यैक्येन भेदाग्रहात्, भेदाग्रहात् अत्र एकः घट्टः तत्तस्य विषये। ततः अग्रे समासे नद्यन्तत्वात् कार्यसिद्धिमाश्रित्य प्रत्याख्यातमिदम् इति अग्रे अस्ति। तर्हि एतद् उभयत्र योजनीयम्। नद्यन्तत्वात् इति अत्र अस्ति। तदन्तत्वादित्ये नद्यन्तत्वं नाम तदन्तत्वं, तदन्तत्वं नाम नद्यन्तत्वम्। अस्माकं विवक्षिता संज्ञा का? नदीसंज्ञा। नद्यन्तत्वं वा तदन्तत्वं वा उभयपदेपि विवक्षितं नद्यन्तत्वमेव अन्ततः। अत्र पुस्तके नकारः स्फुटं दृश्यते, दोषो नास्ति, उभयता सङ्गमने दोषो नास्ति। तर्हि एतेन प्रकरणेन तत्र पङ्क्तिः का अस्ति? अवयवस्त्रीविषयत्वात् सिद्धम् इति भाष्यपङ्क्तिः। का पङ्क्तिः? अवयवस्त्रीविषयत्वात्। अवयवस्त्रीविषयत्वात् सिद्धमित्यनेन अवयवस्य, कस्य? श्रेयसी इत्यस्य स्त्रीविषयत्वा, स्त्र्यर्थबोधकत्वा किं सिद्धं? नदीत्वं सिद्धं। तर्हि एतेन कारणेनैव नदीसंज्ञा भवति चेत् पुनः प्रथमलिङ्गग्रहणं चेत् किमर्थम् अपेक्षितं? कार्यकालपक्षे किं श्रेयसी शब्दः नदी स्त्रियं न वदति वा? वदति, तावता इष्टसिद्धिः। अवयवः श्रेयसी शब्दः यथोद्देशे वा भवतु कार्यकाले वा भवतु स्त्रियं वदति। समुदायस्य अपेक्षा नास्ति, तदन्तस्य नदी संज्ञा प्रयुक्तकार्यं सिद्धमिति अतः योजितम् अनन्तरम्। अतः अत्र कुमारी शब्दे बहुश्रेयसी शब्दे काठिन्यमस्ति, अर्थात् तत्र बहु इति शब्दोऽप्यस्ति, परन्तु कुमारी शब्दे भवताम् अन्यत् किमपि नास्त्यैव, प्रत्ययोऽपि नष्टः। तर्हि अत्र इदानीं कथं नदीत्वम् इत्युक्ते प्रत्ययविशिष्टे कुमारी शब्दे योजमवयवः कुमारी, तस्य स्त्रीविषयत्वात् किं सिद्धं? नदीत्वं सिद्धम् इत्युक्तम्। तर्हि एतेन प्रकरणेन किं गतं? कार्यकालेपि अवयवस्त्रीविषयत्वादेव नदीसंज्ञा भवति, तदर्थं वाक्यस्य अपेक्षा नास्ति इति। तदानीं पृच्छामः, भो एतत् सर्वं भवता अजहत्स्वार्थावृत्तिमादाय उच्यते,
मम तु सः पक्षः एव नास्ति। भवान् स्वपक्षमादाय खण्डनं न कुर्यात्, मम पक्षे स्थित्वा खलु कुर्यात्। एवं नैयायिकेन प्रश्नः पृष्टः, वैयाकरणः भूत्वा खण्डनं न कुर्यात् सभायां, नैयायिकः भूत्वा खलु खण्डनं कुर्यात्। तर्हि तत्र इदानीम् अतः वदति, तर्हि जहत्स्वार्थः चेत् प्रश्ने जहत्स्वार्थः तु नास्ति। यत्र योगार्थस्य अपेक्षा, योगार्थः इत्युक्ते प्रकृतिप्रत्ययविभागजन्यार्थस्य अपेक्षा, अवयवार्थस्य यदा अपेक्षा तदा अजहत्स्वार्था वृत्तिरेव भवति, न तु जहत्स्वार्था इति नियमः। भवतः अतः श्रेयसी शब्दे योगार्थः एव खलु अपेक्षितः। अतिशयेन प्रशस्ता इत्येव खलु उत्तरपदम्। उत्तरपदे योगार्थे किन्न भवितुमर्हति, जहत्स्वार्था वृत्तिर्भवितुं नार्हति इति सिद्धान्तितवान्। तर्हि इदानीम् अजहत्स्वार्थः इति पक्षः एव सिद्धान्तत्वेन सिद्धश्चेत् जहत्स्वार्थायां किम् इति प्रष्टुमेव न शक्यते। एवं खलु, सः पक्षः एव प्रष्टुं न शक्यः। अतः दीक्षितानाम् अत्र निरासः सञ्जातः। तर्हि पङ्क्तिः तत्र इदमपि एकं योजनीयं। दीक्षितैः खण्डनार्थं तैः प्रथमवाक्यं किं लिखितं, स्त्रीत्वविशिष्टार्थमात्रबोधकस्य इति लिखितम्, इत्यभिमानः इत्युक्तम्। एवम् इदानीमपि बहुश्रेयसी शब्दः स्त्रीत्वविशिष्टमात्रार्थबोधको नास्ति। सः पक्षः स्वीक्रियते चेत् कार्यकालपक्षे कथञ्चन अवयवस्त्रीविषयत्वादपि भवितुं नार्हति। तर्हि अवयवस्त्रीविषयत्वादिति वदति भाष्यकारः इत्यनेन किं लब्धं, स्त्रीत्वमात्रार्थकत्वमिति विवक्षा नास्ति, स्त्रियं वक्ति चेत् अलम् इत्यर्थः। कुमारी इत्यत्र भवितुमर्हति। आख्याग्रहणं व्यर्थमेव, आख्याग्रहणं व्यर्थमेव भवति। तन्मात्रबोधकत्व निवेशे न मानं, यौगिकेषु उत्तरपदे जहत्स्वार्थत्वाभावश्च इति तदाशयः। अवयवशब्देन अत्र अवयवशब्दार्थं निरूपयति। अवयवः प्रश्नः इदानीं स एव खलु, कुमारीशब्दे कः अवयवः? बहुश्रेयसी इत्यत्र तु बहुश्रेयसी इति द्वौ स्तः। कुमारीशब्दे कः अवयवः इति पृष्टे वृत्तिप्रवृत्तेः प्राग् या प्रकृतिः सः अवयवशब्देन ग्राह्यः। बहुश्रेयसी इति पदमस्ति, तत्र समासप्रवृत्तेः प्राक् प्रकृतिः का? श्रेयसी। बहु इत्यपि प्रकृते विवक्षिता श्रेयसी, तद्ग्राह्यम्। एवं कुमारी क्यज्वा क्विब्वा यत् क्रियते, कुमारी इति तत्र पूर्वप्रकृतिः, तदत्र ग्राह्यम्। अवयवशब्देन तद्गृह्यते इति लिखितम्। अवयवशब्देनात्र वृत्तिप्रकृतिभूतशब्दग्रहणम्, अत एव क्यजाद्यन्ते न दोषः। तदेव कुमारी करकुटी इति उदाहरणं। तत्रापि इच्छादिविशेषणतया दोषः कः? आदौ दोषः कः अस्ति चेत् खलु निवारणं भवता कृतमिति वक्तव्यं। कः दोषः इति पृष्टे कुमारी शब्दे कुमारीमिच्छति। कुमारी शब्दे इदानीं किम् अस्ति? यः ब्राह्मणः सः अस्ति। कुमारी शब्दार्थः कुमारीमिच्छन् यः ब्राह्मणः सः। तर्हि केवलकुमारी अर्थस्तु नास्ति, अन्योप्यर्थः तत्र सङ्गतः। यथा तत्र भवद्भिः काण्डे इत्यत्र सत्त्वप्रधानप्रातिपदिके इति स्वीकृतं। केवलसत्त्वप्रधानं नास्ति, तत्र अधिकरणशक्तिरप्यस्ति इति खलु उच्यते। तद् तत्रापि किमस्ति? ब्राह्मणादि इच्छादिविषयाः सङ्गताः सन्ति, अतः दोषः प्राप्तः। तदानीं तत्र किमुक्तं? प्रकृतिः गृहीता वृत्तिप्रवृत्तेः कुमारी शब्दादेः स्त्रीलिङ्गार्थबोधकत्वात् इत्येतदुक्तम्। एतदेकं लघुसूत्रमस्ति, समाप्य त्यजामि। इदं भवन्तः सुलभतया अवगच्छन्ति इति कृत्वा इच्छादिविशेषणत्वात् कस्य? कुमारी इत्यस्य। कुमारीमिच्छति इति खलु, इच्छा कुमार्याः विशेषणम्। अत्र यद्यपि घिसंज्ञा नदीसंज्ञा विषये उच्यते चेत् इतोपि एकघण्टा अत्रैव गच्छति। अतिसखिना अतिसख्ये इत्यादि रूपसिद्धिसन्दर्भे बहु इतोपि वक्तुं शक्यते। एतावदलं पङ्क्तिसमन्वयनार्थम् एतावदलं। परन्तु भवद्भिः तत्तु स्मर्तव्यम्, इदं हरदत्तानुरोधेन इत्यत्र हर्तिसखिना इत्यस्य रूपसिद्धिः आदौ स्मर्तव्या। यस्येति च इति सूत्रभाष्यस्य सङ्गमनमत्र कृत्वैव
अरुचिः दर्शयितुं शक्या, अन्यथा हरदत्तानुरोधेन किमर्थं स्वाशयः कः इति न बुध्यते, तत्र न लिखितमपि, नैव लिखितं। ततः अग्रे अचिष्णुधातु ब्रुवां व्योर्यङुमङौ सूत्रार्थः। श्रेयसी इति मात्रे, श्रेयसी इति मात्रे, बहुश्रेयसी शब्देन चिन्तयति, तदन्तत्वात् कार्यसिद्धिः। वृत्ति प्राक् का प्रकृतिः वृत्तेः प्राक् कुमारी इति, तन्निष्ठं स्त्रीत्वमादाय नदीसंज्ञा। एवं बहुश्रेयसी इत्यत्र बहुश्रेयसी इति पदद्वयं वृत्तिप्रवृत्तेः प्राक्, तत्र श्रेयसी शब्दे स्त्र्याख्यत्वमस्ति, तदादाय नदीसंज्ञा। उभयथा उभयथापि समाधानं भवितुमर्हति। नागेशेन तु वर्णस्य वर्णस्य अचिष्णुधातु ब्रुवां व्योर्यङुमङौ। यौगिकाः ये शब्दाः तेषु जहत्स्वार्थावृत्तिः उत्तरपदे आश्रयितुं नैव शक्या। बहुश्रेयसी इति अयं शब्दः, श्रेयसी इति यौगिकः शब्दः, अस्मिन् विषये भवता कदापि किम् आदर्तुं न शक्यते, जहत्स्वार्थ एकार्थी भावः तदादर्तुं न शक्यते। गच्छामि अग्रे। अचिष्णुधातु ब्रुवां व्योर्यङुमङौ, अनुवृत्तिः कापि नास्ति। माम् एकः विषयः भवद्भिः बोधनीयः, अहं बोधनीयः, वृत्त्यर्थः कथं लब्धः। वृत्तिः का अस्ति अचिष्णुधातु ब्रुवां व्योर्यङुमङौ इत्यस्य? यङुमङौ स्तः अजादौ प्रत्यये। आदौ मया किमुक्तम् अस्मिन् सूत्रे? अनुवृत्तिर्नास्ति इति प्रतिज्ञा कृता मया। अनुवृत्तिः नास्ति। सूत्रं किम्? अचिष्णुधातु ब्रुवां व्योर्यङुमङौ। अत्र कुत्र अस्ति प्रत्यये इति? श्नु इत्यनेन आक्षिप्यते। केन आक्षिप्यते? कस्मिन् पादे अस्ति इदं सूत्रम्? कस्मिन् अधिकारे अस्ति? अंगाधिकारे अस्ति। अंगसंज्ञा अपेक्षिता चेत् पुरतः प्रत्ययेन भवितव्यम् इति कृत्वा प्रत्ययः आक्षिप्यते। कुत्र प्रत्ययेन भवितव्यं? पुरतः प्रत्ययेन भवितव्यं। कुत्र भवितव्यं? पुरतः। तर्हि पुरतः प्रत्ययः अस्ति चेत् तस्य निर्देशः कथं कार्यः? प्रत्यये इत्येव कार्यः। यद्यपि प्रत्ययस्य आक्षेपः कथम् आक्षेपः? प्रत्यये इत्याक्षेपः। अन्यथा अजादौ प्रत्यये इत्यर्थः न लभ्यते। किमर्थम्? तदादिविधिर्न भवति। तदादिविध्यर्थं विशेषणविशेष्ययोरुभयोः सप्तम्यन्तत्वम् अपेक्षते। यस्मिन् विधिस्तदादावद्ग्रहणे। एवं खलु? तर्हि अतः किमाक्षिप्यते? प्रत्यये इत्याक्षिप्यते। प्रत्यये केन आक्षिप्तम्? अंगेन आक्षिप्तम्। तर्हि आक्षिप्तस्य कुत्र अन्वयः वक्तव्यः? अंगेन सह। तर्हि अजादिप्रत्ययपरकं यदङ्गम् इति खलु अन्वयः वक्तव्यः। सत्यं? तस्मात् तर्हि सूत्रार्थः तथैव लिखितः। कः लिखितः? श्नु प्रत्ययान्तस्य, श्नु इति कश्चन प्रत्ययः, प्रत्ययग्रहणे तदन्ताः ग्राह्याः, अतः श्नु प्रत्ययान्तस्य इवर्णोवर्णान्तस्य धातोः भ्रू इत्यस्य च अंगस्य। कस्य भवति? अंगस्य। कदा? अजादौ प्रत्यये यङुमङौ स्तः। एवं अजादौ प्रत्यये इत्यस्य कुत्र अन्वयः कृतः? अंगेन सह एव अन्वयः कृतः। एतत् किमर्थं वदामि पुनः, भवन्तः किञ्चित् अन्यत् स्मरन्तु इति। प्रत्ययाक्षिप्तस्य अंगस्य एङ्ग्रस्वाभ्यां विशेषणात् नेह हेकतरत् कुलेति। स्मरन्ति वा? कुत्र अस्ति इदम्? एङ्ग्रस्वात् सम्बुद्धेः। तत् समानमत्र इदानीं। येन आक्षिप्तं तत्तेन सह अन्वयं प्राप्तं।
तर्हि अन्वयः कथम्? इवर्णो वर्णौ अत्र स्थानीभूतौ, इवर्णो वर्णौ स्थानीभूतौ। तर्हि श्नु भ्रू धातु इवर्णो वर्णौ एतावन्तः अत्र वर्तन्ते। श्नुभ्रुवोर्विषये विशेषणस्य अपेक्षा नास्ति। कश्चित् परः ह्यः एव उक्तवान् सम्भवव्यभिचाराभ्यां हि ह्यः इव स्याद्विशेषणम् अर्थवत्। सत्यं खलु? अत्र सम्भवोऽपि नास्ति, व्यभिचारोऽपि नास्ति, किमपि नास्ति। उकारान्तः एव श्नुप्रत्ययान्तस्तिष्ठति। भ्रूशब्दः सर्वदा उकारान्तः एव, तस्मात् व्यभिचारो नास्ति। अतः इवर्णो वर्णयोर्विशेषणत्वम् अनयोर्व्यर्थं न अपेक्षितम्, अतः न योज्यते। कुत्र योज्यते? धातुना सह योज्यते। धातुः इवर्णो वर्णो विशेषणीभूतौ, अतः इवर्णो वर्णान्तस्य धातोः इत्यर्थः कल्प्यते। समीचीनम्। एवमेव अर्थः लब्धः। तस्मात् इष्टसिद्धिः प्रकृतरूपं किमासीत्? किं साधयितुं प्रवृत्ताः वयमिदानीं? तदादौ स्मर्तव्यं। कौमुद्यां कस्मिन् प्रसङ्गे अस्य सूत्रस्य प्रसक्तिः? कुमारी शब्दः। अतः पूर्वं स एव शब्दः शब्दरत्नकारेण स्मारितः। कुमारी शब्दे कुमारीमिच्छन् कुमारीवद् आचरन् वा ब्राह्मणः कुमारी इति ईकारान्तकुमारी शब्दे धात्ववयवः अयम् ईकारः। कथं? सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञा विशिष्टस्य ईकारस्य पुनः क्विपं कृत्वा प्रातिपदिकत्वं कृत्वा सुप्रत्ययः। क्विबन्ताः धातुत्वं न जहति, प्रातिपदिकत्वं न मुञ्चति, उभयमस्ति तेषु। अतः प्रकृतिवदनुकरणं भवति इत्यस्य वैकल्पिकत्वं स्वीकृत्य कदाचित् धातुत्वं कदाचित् प्रातिपदिकत्वं। यदि धातुत्वं स्यात् तर्हि प्रातिपदिकत्वमेव न स्यात्, सूत्पत्तिः कथम्? एवं खलु? यदि धातुत्वमेव न स्यात् तर्हि अस्य सूत्रस्य प्रसक्तिः कथम्? उभयं न शक्यते। अतः क्षियः इति निर्देशात्, क्षियो दीर्घात् सूत्रे क्षियः इति निर्देशात् अस्याः परिभाषायाः अनित्यतामादाय कदाचित् धातुत्वं, प्रातिपदिकसंज्ञायां कर्तव्यायां धातुत्वं नास्ति, इयङुमङि कर्तव्ये धातुत्वम् अस्ति इति च स्वीकृत्य कुमारी शब्दे अस्य प्रसक्तिः। तर्हि प्रसक्तस्तु अस्ति, भवति न वा इति अग्रे द्रष्टव्यम्। आदौ सूत्रार्थः एव वर्ण्यते, अत्र अन्यत् किमपि न क्रियते। एवं क्रियतां भवता विशेषणानाम् अन्यथा व्याख्यानं कृतम्। विशेषणीभूतौ कौ? इवर्णो वर्णौ। तयोः एवं व्याख्या क्रियताम्। कथं? श्नुप्रभृतीनाम् इवर्णो वर्णयोर्यङुवङौ स्तः। श्नुप्रभृतयः के? श्नु धातु भ्रू एतेषां यः इकारः यो वा उकारः तस्य इयङ् उवङ् भवति इत्यर्थः। परन्तु अत्र लाघवमप्यस्ति। किं लाघवं? ङित्वं नैव कर्तव्यं। किं न करणीयं? ङित्वं न कर्तव्यं। कथं न कर्तव्यं? कस्य स्थाने इयङ् विधीयते इति निर्देशः कृतः? श्नुप्रभृतीनां यः इकारः तस्य इयङ्। तर्हि कस्य इयङ्? इकारस्यैव इयङ्। सर्वादेशस्य प्रसङ्गः एव नास्ति, स्थानिकः इकारः। श्नुप्रभृतीनां यः उकारः इत्युक्तं, तर्हि कस्य स्थाने उवङ्? उकारस्य। तर्हि सर्वादेशस्य प्रसङ्गः एव नास्ति, ङिच्च इत्येतत् नापेक्षितम्। अतः ङित्वं व्यर्थं भविष्यति। एवं खलु? पूर्वं कः अर्थः अस्माभिः स्वीकृतः? कः अर्थः स्वीकृतः? श्नुप्रत्ययान्तस्य इवर्णो वर्णान्तस्य धातोः। सम्यक् खलु? इदा कः अर्थः जातः तदानीम्? इवर्णो वर्णो कस्य विशेषणीभूतौ? धातोः विशेषणीभूतौ। तर्हि तद्विशेषणत्वे इवर्णान्तः धातुः अत्र स्थानी। इवर्णान्तः धातुः अत्र स्थानी। तर्हि कुमारी इति स्थानी। सत्यं? तत्र इदानीम् अन्तादेशः भवेदित्येतदर्थं किं कृतं? इयङ् कृतं। चरितार्थं भवति स्म। इदानीं किं स्वीकृतम् अस्माभिः? श्नुप्रभृतीनाम् इवर्णो वर्णयोः इयङुवङौ इत्युच्यमाने स्थानित्वेन निर्दिष्टस्तु इकारः उकारश्च। तर्हि सर्वादेशस्य अपेक्षा
अन्तादेशस्य अपेक्षा वा भेदं न जनयति, तस्मात् ङित्वं व्यर्थं भवति इति। अतः एवम् अस्माभिः अन्वयः न क्रियते। तो भवान् तु दुष्टः अस्ति। कथं दुष्टः? ङित्वं व्यर्थं भवति इति कृत्वा एवम् अन्वयं न करोति। अहं वदामि ङित्वं त्यजतु। न्यूनता खलु इयं वङौ इत्यत्र अकारद्वयं न पठनीयम्। अर्धमात्रालाघवेनैव पुत्रोत्सवः, अत्र तु एकमात्रालाघवं जातं। तर्हि आनुकूल्यमस्ति इति प्रश्ने अयं प्रश्नः योग्यः न भवति इत्येव इतः ऊर्ध्वं विव्रियते। एवमन्वयः न शक्यः। श्नुप्रभृतीनां इवर्णो वर्णयोर्यमुमङौ इत्ययमन्वयः न शक्यः इत्येव इतः ऊर्ध्वं विव्रियते। इह इवोरिति धातोरेव विशेषणं न तु श्नुभ्रुवोः अव्यभिचारात् इत्याह इवर्णो वर्णान्त धातोः इति। एवं ततः श्नुप्रभृतीनाम् इवर्णो वर्णयोरिति व्याख्याने तु इयं वङोर् ङित्वं व्यर्थं भवतु व्यर्थम् इति चेत् न। दोषोऽप्यस्ति। कः दोषः? वैयधिकरण्यं दोषः। संभवति सामानाधिकरण्ये वैयधिकरण्यस्य दुरुपपादत्वात्। तर्हि कथमयं दोषः? सर्वत्र तु वयम् एतदेव वदामः, सामानाधिकरण्यं शक्यते चेत् वैयधिकरण्यं न करणीयं। कथं वैयधिकरण्यं न करणीयम्? अयं दोषः कथम्? उदाहरणे पश्यामः। कथं भवति? आदौ वैयधिकरण्यं नाम किम् इति तत्र दृष्ट्वा अत्र आगच्छामः। नीलः घटः इत्यस्ति। नीलाभिन्नो घटः इति भेदः। सामानाधिकरण्यं। नीलशब्दवाच्यः घटः, घटशब्दवाच्यः नीलः, उभाभ्यां समानार्थबोधकत्वाद् एतयोः सामानाधिकरण्यम्। देवदत्तस्य पुत्रः गुरुः। देवदत्तस्य गुरुः, देवदत्तस्य गुरुः। तर्हि देवदत्त किं वक्तव्यं? तत्र गुरुः इत्यत्र शिष्यत्वसम्बन्धः वक्तव्यः। शिष्यत्वसम्पादकः अयं गुरुः। यतोहि कः प्रथमान्तः विशेष्यः भवति, षष्ठ्यन्ते प्रथमान्तः एव विशेष्यः भवति। तर्हि अत्र इदानीं प्रथमं यदुदाहरणं नीलः घटः इति, अत्र विशेषणविशेष्यभावं त्यक्त्वा अन्यस्य कस्यचित् सम्बन्धस्य अपेक्षा नास्ति। विशेषणविशेष्यभावं त्यक्त्वा अत्र अन्यस्य कस्यापि सम्बन्धस्य अपेक्षां विना अन्वयः भवति यत्र सामानाधिकरण्यमस्ति। एवं यत्र तु अत्र देवदत्तः गुरुर्नास्ति, तयोर्मध्ये तर्हि भेदः अस्ति। यदा तयोर्मध्ये भेदो अस्ति तर्हि वैयधिकरण्यमेव भवेत्। एवं तर्हि तत्र देवदत्तः विशेषणं, गुरुः विशेष्यः, विशेषणविशेष्यभावस्तु अस्ति। तेन सह कः अस्ति? षष्ट्युपपादकः अन्यः अपि कश्चन गुरुशिष्यरूपसम्बन्धोऽप्यस्ति। द्वितीयोऽपि कश्चन अपेक्षितः भवति सम्बन्धः। तर्हि विशेषणविशेष्यभावम् अतिरिच्य अन्योऽपि कश्चन अपेक्षितः भवति इति कृत्वा अधिकं जातम्। आधिक्यं नाम गुरुत्वं, गुरुत्वं दोषाय, अतः वैयधिकरण्यं दोषः इत्युच्यते। प्रकृते कथं? प्रकृते प्रथमम् अस्माभिः कथमन्वयः कृतः? इवर्णो वर्णौ धातुविशेषणीभूतौ। तर्हि धातोः इवर्णः विशेषणं। कथमन्वयः? विशेषणत्वात् तदन्तविधि वैयाकरणनयानुरोधम् इवर्णान्तः इस् इक्वल् टु धातुः। इवर्णान्तः कः? धातुः। तर्हि इवर्णान्तशब्दस्य कः अर्थः? धातुः। धातुशब्दस्य इवर्ण विशेषणी विशेष्यभावम् अपेक्ष्य अन्यः कोऽपि अन्यः सम्बन्धः अत्र नापेक्षितः। भवता कथं व्याख्यानं कृतं? श्नुप्रभृतीनां यः इकारः, पश्यन्तु अत्र षष्ठी आगता पूर्वमेव। श्नुप्रभृतीनां यः इकारः धातोः
यः इकारः तर्हि धातोः इकारस्य च अभेदस्तु नास्ति सम्बन्धः। इदानीम् अभेदस्तु नास्ति। धातोरिकारयोर्मध्ये कश्चन अवयव अवयविभावः सम्बन्धः वक्तव्यः। तर्हि विशेषण विशेषभावापेक्षया अवयव अवयविभावः इति अतिरिक्तसम्बन्धः स्वीकरणीयः। अयं गुरुभूतः जातः इदानीं। सम्यक् वा? अतः वैयधिकरण्यञ्च दोषः इति। एकं तु ङित्वं व्यर्थं भवति इति दोषः नास्ति, ङित्वं त्यक्तव्यमिति पृष्टे न न वैयधिकरण्यमपि कर्तव्यमिति दोषः भवतु। कदाचित् तु भवता वैयधिकरण्यमप्याश्रियते। यथा यथा वैयधिकरण्यमस्ति। धात्ववयवसंयोगपूर्वो न भवति यः इवर्णः तदन्तः यः धातुः इवर्णान्तः यः धातुः समानाधिकरण्यमेव कृतं। वैयधिकरण्यं प्रत्ययावयवत्वम् इति पर्यन्तं गम्यते चेत् प्रत्ययावयवः यः शः सः तत्र शक्यते। प्रसिद्धम् उदाहरणमस्ति, भवन्तः वदन्ति वा इति पश्यामि। वैयधिकरण्यम् अस्माभिः आश्रियते। ऊदुपधायाः गोहः प्रसिद्धम् उदाहरणम्। षष्ठीस्थाने योगा इति सूत्रं यत्र न प्रवर्तते उदाहरणमिति पृष्टे इदमेव उदाहरणं दीयते। ऊत् उपधायाः गोहः। गोहः इत्यत्र षष्ठी अस्ति। अस्याः षष्ठ्याः स्थानमित्यर्थो न। कुतः? अवयवार्थस्य निश्चितत्वात्। तर्हि गोहः अवयवः यः उपधाभूतः वर्णः गुः उकारः इति पर्यन्तं गम्यते। तत्र वैयधिकरण्यमेव आश्रितं। तर्हि सर्वत्र वैयधिकरण्यं नैव आश्रितम् इति तु नास्ति भवता। अत्र आश्रित्यैव व्याख्यानं करोतु। कः दोषः? दोषः अस्ति। तं दोषमेव इतः ऊर्ध्वं दर्शयति। क्षिपति अद्युतत् दिदिवतुः ऊयतुः इत्यादौ च अतिव्याप्तिः इति अयं दोषः। वस्तुस्थित्या अयं दोषः। पूर्वद्वयं तु परिहर्तुं शक्यं। यतोहि लक्ष्यानुसारात् व्यवस्था इति कृत्वा वयं कदाचित् वैयधिकरण्यं सामानाधिकरण्यं कल्पयामः। किञ्च लाघवमप्यस्ति वैयधिकरण्ये, ङकारः न करणीयः इति। परन्तु अतिप्रसक्तिस्तु न वारयितुं शक्यः इति अयं दोषः। इदानीं मां वदन्तु, क्षिपति इति कस्य रूपं? क्षिप् धातोः कस्मिन् गणे? शविकरणः भवेत्, गुणो नास्ति। क्षिपति सूत्रार्थः कः? धात्ववयवः यः इकारः अस्ति वा अत्र? क्षिप् इत्यत्र इकारः। अस्य किं भवति? यङ् भवति। कदा? अजादौ प्रत्यये अति इति पुरतः अस्ति। इकारस्य अग्रे अकारः भवेत् इति नास्ति भवतः। इदानीं पूर्वं कथमासीत्? इवर्णो वर्णान्तस्य धातोः इति विवक्षा उक्ता। तर्हि धातुः कीदृशः? इवर्णान्तः भवेत् इत्युक्तम्। इदानीम् इवर्णान्तस्य अपेक्षा नास्ति, धातौ इकारः भवेत्। अस्ति वा इकारः? अस्ति। अजादिप्रत्ययः अस्ति वा? अस्ति। तर्हि क्रियतां यङ् इति एकम्। द्वितीयम्, एवं बहुत्र शक्यते। कानिचन उदाहरणानि। अद्युतत् कस्य? द्युतधातोः। कस्मिन् लकारे? लुङ् लकारे। लुङ् लकारे। यतोहि द्युतधातोः गुणो अस्ति। द्योतते, द्योतयति। अस्य लुङ् पुषादिद्युतादिलुदितः परस्मैपदेषु इत्यनेन चिलेः स्थाने अङ् भवति। अङ् भवति। अकारः अजादिप्रत्ययः। तर्हि अत् इति पुरतः प्रत्ययः अस्ति। अद्युत् अत्। अजादो प्रत्यये परतः द्यु इत्यत्र उकारस्य किं भवतु? उवङ्। यतोहि धातोरवयवः उकारः इदानीमप्यस्ति। तृतीयं, दिदिवतुः। दिवधातोः लिटि मध्यमपुरुषे अतुस्। अतुसि परतः दिव् दीदीव् स्थानद्वये अस्ति अत्र। इदानीं नागेशस्यानुसारेण द्वितीय इकारस्य प्रथमस्य धातुत्वं नास्ति इति तस्य अभिप्रायः। अस्तु, तत् त्यजतु। कुत्रचित् वा भवतु, भवति तु सत्यं, क्लेशस्तु अस्ति। तर्हि दिदिव् अतुस् इत्यवस्थायां स्यात्। अनन्तरं
तस्यापि धातुमस्ति इति अस्ति। सः अन्यः विषयः भवतु। ऊयतुः इति अन्तिमम्। ऊयतुः इत्यत्रापि ऊ अतुस् ऊयु अतुस् इत्यवस्थायाम् उकारस्य उव्यतुः अभ्यासस्यासवर्णे इत्यनेन अत्र जातः अस्ति पूर्वम्। इदानीम् उवङ् अपि भवतु इति अत्र इदानीं दोषः। तर्हि भवदुक्तरीत्या यदि व्याख्यायते एतान्येव, एतानि तु परिगणितानि न, एतानि तु उदाहरणभूतानि। एवं तु यः कोऽपि धातुः इकारमध्यः यस्य त पुरतः कित् ङित् प्रत्ययः लभ्यते, अन्यथा तु गुणः भविष्यति। गुणः यङ् वङोः बाधकः। अतः उदाहरणानि तथैव दत्तानि। एकत्र अङ्, एकत्र श, एकत्र लिट्, द्वाभ्याम् अत्र लिट् लकारेण स्थितम्। अतः सर्वत्र कित् ङित् प्रत्ययः एव, अङ् अस्ति ङित्, अतः तादृशमेव उदाहरणं दत्तम्। अत्र सर्वत्रापि इयङ् अवङोः अतिप्रसक्तिरस्ति इति दोषः। अवगतम्? च अतिव्याप्तिः तद्वारणाय विवर्णयोः अच्परत्वेन विशेषणे तु क्लिष्टता। भो एतत् सर्वं नास्ति। इकारः अचिपरतः भवेत्, इकारः अचिपरतः भवेत्। तथा कर्तव्यं चेत् इकारः द्विवारम् अपेक्षितः भवतः। एकः धातोः विशेषणम्, एकः अचः विशेषणम्। अचः पूर्वं वर्तमानस्य इकारस्य, धातोरवयवभूतस्य इकारस्य क्लिष्टता। अतः एतस्य वारणार्थम् अचिपरतः इति वदामि। क्षिप् धातौ इकारस्तु अस्ति, परन्तु पकारः अस्ति अग्रे, अतः न भवति इति वदामि इति वक्तुं क्लिष्टता। अतः एतद् व्याख्यानं दुष्टम् इत्युक्तम्। स्थानतः इति भावः इयं भवति। शब्दरत्नकारः अत्र किञ्चित् अन्यदपि चिन्तयति। कथं क्लिष्टता इति। स्नुप्रभृतीनामिति तदन्ताङ्गानाम् इत्यर्थः दोषः इति सामानाधिकरण्ये विशेषणविशेष्यभावमात्रम् एतदुक्तं। वैयधिकरण्ये तु भेदसम्बन्धः स च इति। स च इत्युक्ते विशेषणविशेष्यभावः। भेदसम्बन्धः विशेषणविशेष्यभावस्तु त्यक्तुं न शक्यः, सः सर्वत्र भवति। तर्हि विशेषणविशेष्यभावश्च इति गौरवं दोषः इत्यर्थः। इदमुक्तं। दिदिवतुः इति अत्र यणापत्तिः। अत्र इदानीं सः पृच्छति, दिदिवतुः इत्यत्र भवता इयम् आपत्तिर्दर्शिता, इदं दुष्टं भो। दिदिवतुः इत्यत्र अनेकाजङ्गं वर्तते। अनेकाजङ्गे इयं भवति वा? एरनेकाचो संयोगपूर्वस्य इति भवेत् खलु। यदि भवता तत्रापि एवमेव व्याख्यानं क्रियते, विवर्णान्तः धातुः इति नोच्यते, तत्रापि धातोः इकारः इत्युच्यते, तत्रापि तर्हि यण् भवति इति व्याख्यानं करोतु। इयङ् न, दोषस्तु अस्ति, इयङ् वा यण् वा। यणापस्थित् तत्रापि तद्रीत्या वैयधिकरण्या। यदि यण्विधौ सामानाधिकरण्यमेव तदा इयङ् एव आपत्तिः। यदि अग्रिमसूत्रे भवता सामानाधिकरण्यं स्वीक्रियते, विवर्णान्तधातुः इति, अत्र वैयधिकरण्यं, तत्र सामानाधिकरण्यं स्वीक्रियते, तदानीं तु अत्र इयङ् एव आपद्यते। कथञ्चित् दोषः अस्ति इत्यत्रैव तात्पर्यम् आगतं। परन्तु अत्र सर्वत्र दोषं सः परिहरति। कथं परिहरति? क्षिप् धातोः इयङ् भवतु, किं भवति? क्षीयु प अति। एवं खलु, क्षीयु प अति, लोपो व्यर्वलि करोतु, किं भवति? क्षिपति। यकारस्तु लुप्तः, लोपो व्यर्वलि। एवम् अग्रे द्वितीय उदाहरणे अद्युतत्। द्युत् धातुरस्ति, तकारः पुरतः अस्ति वल्, उवङ्कृतः द्यु व त् अत्, तकारे परतः वकारस्य लोपः, लोपो व्यर्वलि। अद्युतत्, दोषो नास्ति। तृतीयं दिदिवतुः, अत्रापि किमन्तः धातुः अयं? वान्त, दिव् इति जातमस्ति। तर्हि वकारः पुरतः अस्ति, यद् वल् अस्ति सः, पूर्वं वर्तमानस्य यकारस्य लोपः। दिदिवतुः रूपमपि तदपि सिद्धं। कुत्र दोषः? तत्र तु दोषः।
कथं दोषः? यकारे परतः लोपोऽव्यर्वलि कर्तुं न शक्यते। पुरतः यकारः अस्ति, लोपोऽव्यर्वलि इति भवितुं यकारः एकः एव अवघातरूपः। यकारे एव न भवति लोपोऽव्यर्वलि, अन्यत्र सर्वत्र हलि भवति। अत्र तु प्रकृते यकारः एव अस्ति, तत्र तु वकारः श्रूयते एव इत्ययं दोषः। अतः तत्र दोषमार्जनं क्लिष्टम् इति। किञ्च वैकल्पिकलोपमपि केचिदिच्छन्ति। अत्र एवं वारयामः, असिद्धं बहिरङ्गमन्तरङ्गे, एवं वारयामः। परिभाषा अस्माकं प्रसिद्धा अस्ति, अन्तरङ्गे कर्तव्ये बहिरङ्गस्य असिद्धत्वं स्वीकुर्मः। एवञ्च कृत्वा दोषः वार्यते इति काचित् शङ्का। पश्यन्तु किं लिखति शब्दरत्नकारः, विवृणोति। न च एषु लोपेन निर्वाहः। लोपेन निर्वाहः न शक्यः। कथं न शक्यः? प्रत्ययनिमित्त इयङादेः असिद्धत्वात् इति अस्य हेतुः। कथं हेतुः? भवता क्षिपति इत्यत्र अकारं निमित्तीकृत्य इयं क्रियते। लोपः किं निमित्तीकृत्य क्रियते? तकारं निमित्तीकृत्य। बहिर्भूतः अकारः, तमिन्निमित्तीकृत्य इयङ्, पूर्वमस्ति तकारः, तं निमित्तीकृत्य लोपः। तर्हि बहिर्भूतनिमित्तकः इयङ् अन्तरङ्गे लोपे कर्तव्ये असिद्धः। तर्हि असिद्धश्चेत् कथं भवता लोपेन साधितम् एतावत्पर्यन्तं? तत्र बहिरङ्गम् अन्तरङ्गम् इत्यत्र स्थितिद्वयमस्ति। अत्र प्रकृते पूर्वं पूर्वम् अन्तरङ्गं, परं परं बहिरङ्गम्। परं निमित्तम् अस्ति चेत् तत् बहिरङ्गम्। इयङः निमित्तं किम्? अजादिप्रत्ययः। अजादिप्रत्ययः धातोः अग्रे अस्ति, धातोरपेक्षया अग्रे अस्ति। अग्रे वर्तमानं प्रत्ययं निमित्तीकृत्य इयङुमङो भवतः। धातोः एव अवयवं निमित्तीकृत्य लोपः भवति। तर्हि धातोरवयवमात्रत्वेन जायमानः लोपः अन्तरङ्गः, प्रत्ययं निमित्तीकृत्य जायमानः बहिरङ्गः। बहिरङ्गकार्यम् अन्तरङ्गे लोपे कर्तव्ये असिद्धम्। असिद्धं चेत् इयङुमङौ ज्ञानं नास्ति, तर्हि लोपोऽव्यर्वलि कदापि कार्यमेव अत्र न करोति। तर्हि भवता कथम् एतावत् दोषवारणं कृतं? एतावत्पर्यन्तं तु कृतम् अस्माभिः, कथं दोषवारणं कृतम् इति पृच्छति। दोषवारणं कृतं, कथं कृतम्? एषा परिभाषा अनित्या। असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषा अपि तु अनित्या, क्वचिन्न प्रवर्तते। अत एव नाजानन्तर्ये बहिष्टप्रक्लुप्तिः इत्यादि परिभाषाः तस्यैव अपवादत्वेन आरब्धाः। एवं वा? अन्तरङ्गबहिरङ्गभावो वा? तकारं निमित्तीकृत्य लोपः क्रियते। लोपस्य कारणं किं? तकारः। लोपस्य कारणं तकारः। इयङः कारणम् अजादिप्रत्ययः अकारः इति स्वीक्रियताम्। अकारः इयङः वा उवङः वा कारणम्। अकारः पूर्वमस्ति वा तकारः पूर्वमस्ति? पूर्वम् उपस्थितम् अन्तरङ्गं। परं यः अस्ति सः परः कः? तर्हि तं निमित्तीकृत्य यत् कार्यं तत् किं? बहिरङ्गम्। उवङ् तर्हि इयं च किं? बहिरङ्गम्। तकारं निमित्तीकृत्य कार्ये कर्तव्ये असिद्धं। न ज्ञायते, न ज्ञायते चेत् लोपो न भवति। तर्हि कथम् एतावत्पर्यन्तं वार्यते? तदुत्तरं दत्तम्। एषा परिभाषा अनित्या, सर्वदा न प्रवर्तते। अनित्यत्वात् अस्माभिः दोषः वार्यते। अस्तु, वार्यताम्। ऊयतु इत्यत्र किं करोति? तत्र भवान् असिद्धं बहिरङ्गमन्तरङ्गे इति वा स्वीकरोतु, किमपि वा आनीय स्थापयतु, लोपः न शक्यः। लोपशाकल्यस्य इति करोमि। लोपशाकल्यस्य इत्यस्य कृते अकारः अपेक्षितः। अवर्णपूर्वयोः पदान्तयोर्यवयवोर्लोपः। यतोहि यकारे परतः लोपविधायकं तदेकं सूत्रमस्ति। लोपो व्यर्वलि इत्येतिवत् अशि परे अश्मध्ये यकारोऽप्यस्ति। यकारे परतः लोपं कर्तुं तदेकं सूत्रमस्ति इति चिन्तयति सा। परन्तु अत्र तु अकारोपि निमित्तं, पदान्तत्वं निमित्तं, तानि निमित्तान्येव नत्र सन्ति।
नैव सम्भावना एव नास्ति। अत्र वैकल्पिकत्वपङ्क्तिः लोपशाकल्यस्य इति विषयेन अत्र वैकल्पिकत्वपदं कस्य विषये असिद्धं बहिरङ्गमन्तरङ्गे इत्यस्य विषये तत् अस्ति। अत्र किं प्रत्ययनिमित्त इयङादेः असिद्धत्वात् अनित्यत्वात् तदभावेपि आह। अनित्यत्वात् नाम कस्य परिभाषायाः अनित्यत्वात् सा परिभाषा नास्ति इति वदति चेदपि ऊयतुः इत्यत्र तु तदवस्थः दोषः। का क्लिष्टता तर्हि? भवतः कोऽपि क्लेशः आसीत्? का सा क्लिष्टता? अजादिप्रत्ययस्य अङ्गांशे उत्थिताकाङ्क्षत्वात् इति भावः। यतोहि मया पूर्वं तदेव व्याख्यातं। किं भोः? मास्तु अवरुणति। पूर्वं मया तदेव खलु उक्तं। केन किम् आक्षिप्यते इत्युक्तम् अङ्गेन प्रत्ययः। तस्य कुत्र अन्वयः? तर्हि इकारेण कथम् अन्वयः भवितुमर्हति? इकारेण आक्षिप्तो वा? न, येन आक्षिप्तः तेन सह अन्वयः। तत्र आकाङ्क्षा द्विविधा, उत्थिताकाङ्क्षा, उत्थाप्याकाङ्क्षा। गुरुः शिष्यं कथं पाठयति? उत्थाप्याकाङ्क्षया पाठयति। एवं खलु? शङ्कामपि तु अहमेव स्थापयामि, उत्तरमपि तु अहमेव वदामि इत्युक्ते तर्हि एषा भवति उत्थाप्य आकाङ्क्षा। उत्थाप्य आकाङ्क्षया अन्वयापेक्षया उत्थितायाः आकाङ्क्षायाः शमनम् अनुकूलकरं, लघुभूतञ्च। कार्यद्वयं न करणीयम्, एकमेव करणीयं। तस्मात् यत्र यस्य अन्वयः तत्रैव। तस्मात् अचि इत्यस्य कुत्र अन्वयः? अङ्गेन सह अन्वयः, इकारेण सह अन्वये मानं नास्ति इत्यतः दीक्षितेन्द्रेण प्रथमं या व्याख्या कृता सूत्रार्थः श्नुप्रत्ययान्तस्य विवर्णोवर्णान्तस्य धातोः भ्रू इत्येतस्य च अङ्गस्य अजादो प्रत्यये यङो भवतः इत्येतत् अत्र सिद्धम्। अस्तु, ततः अग्रे एरनेकाचो इत्यस्ति। किञ्चित् कौमुदीं दृष्ट्वा आगच्छन्तु। येषामपि प्रातः क्लेशः जातः। मया तु कौमुद्यपेक्षया बहिः नैव गतं। प्रातः कौमुदीं त्यक्त्वा अहं बहिः नैव गतवान्। किञ्चित् अतः भवन्तः कौमुदीं पश्यन्तु। एरनेकाचः इत्यत्र यतोहि तत्र आवृत्त्या द्विः अन्वयः असंयोगपूर्वो न भवति यः इवर्णः तदन्तः यः धातुः इत्येवं सर्वम् अन्वयः अस्ति। तत् किञ्चित् दृष्ट्वा आगच्छन्तु। किमपि न ज्ञातमित्यस्ति वा? सुलभमस्ति वा? अथवा मया उक्ते दोषः अस्ति चेत् तदपि वदन्तु, परिष्कर्तुम्। अतः मया उक्तम् अहमपि तु पठामि भवद्भिः सह, नाहं पाठयामि। कुत्र कुत्र पठति? इदानीं या पङ्क्तिः पठिता तत्र वा? कुत्र?